ओम ध्यायेत, वहीं पे बीच में पूजा करते रहेगा अक्षत चंदन से। ध्याये सदसमिति मंडल मध्यवर्ती नारायण सरसिदा सरसन्निविष्टा कयूर मकर कुंडलवान किरीटी हारे हिरण्मय पौधृत संग चक्र। ओम यही सूर्य सहस्रांशो तेज राशि जगत्पते अनुकंप्य दत्ता क्रियाणार्घ दिवाकर। अर्घ्य दे दीजिए तो यहीं पे। ओम अर्घ्य, ओम यही अर्घ्यम समर्पयामि अनया पूजया सूर्यादि नवग्रह प्रियंताम नमः। अर्घ्यम निवेदयामि। श्वेताक्षता पूजयेत से सफा अक्षत से पूजा करते रहिएगा। सूर्य दक्षिण पार से, सूर्य भगवान का दक्षिण तरफ में ईश्वराय नमः। भूर्भुवः दक्षिण पार से विष्णवे नमः। भगवान दक्षिण बुध का दक्षिण साइड में विष्णवे नमः। भू विष्णु का मैं पूजयामि। गुरु जी का दक्षिण तरफ में गुरु भगवान ब्राह्मणे नमः। ब्राह्मणे भू ब्राह्मणा स्थापय पूजयामि ब्राह्मणे नमः। शुक्राचार्य का दक्षिण तरफ में इंद्राय नमः। भू इंद्रा स्थापय पूजयामि इंद्राय नमः। शनि का दक्षिण तरफ में पार्श्वे नमः, पार्श्वे यमाय नमः। गंधाक्षतोत्सारण समर्पयामि भू यमाय नमः स्थापयामि पूजयामि। राहु का दक्षिण तरफ में पार्श्वे बलि कालाय नमः, कालाय नमः गंधाक्षतोत्सारण समर्पयामि भू कालाय स्थापय पूजयामि। केतु का दक्षिण तरफ में चित्रगुप्ताय नमः, चित्रगुप्ताय नमः आवस्थापय पूजयामि चित्रगुप्ताय नमः, ओ चित्रगुप्ताय नमः। प्रत्येकं वैदिक मंत्रेण नाम जपं पंचचारेण पूजयत् गंधाक्षतोत्सारण समर्पयामि। सूर्य का वाम भाग में अग्नि भाग में भू अद्वै नमः अभय पूजयामि आवह स्थापयामि। भूम का वाम भाग में पार्श्वे धराय नमः, भू धराय नमः स्थापय पूजयामि। बुध का वाम भाग में पार्श्वे विष्णु, वो विष्णवे नमः विष्णु स्थापय पूजयामि। गुरु का पार्श्व भाग में इंद्राय नमः, वो इंद्राय स्थापय पूजयामि इंद्राय नमः इंद्र स्थापय पूजयामि। ओम भृगु, गुरु का भृगु बार पार्श्वे इंद्राय नमः इंद्राय नमः इंद्र स्थापय पूजयामि। ओम शुक्राय नमः शुक्र स्थापय पूजयामि। प्रजापति शनि का सामने में शनि का प्रजापति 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 स्थापय पूजयामि। राहु का सामने में ओम पार्श्व स्थापय भू सर्पिभ्यो नमः स्थापय पूजयामि। केतुर पार्श्व कारण संपूज्य आवानमापनं वाद्यम अर्घ्यम आचमनीयं गन्धाक्षतपुष्पाणि समर्पयामि। ओम विनय एकादि पंचलोकपालेभ्यो उत्तरा भूपूजयत् भूर्भुवः स्वः विनायकाय नमः। भूर्भुवः ओम राहु उत्तर भागे, राहु का उत्तर भाग में विनायकाय नमः। ओम भूर्भुवः स्वः विनायकाय स्थापय पूजयामि। दुर्गा स्थापय पूजयामि। भू दुर्गाय नमः स्थापय पूजयामि। सूर्य का उत्तर भाग में वायवे नमः, वायवे नमः स्थापय पूजयामि। राहु का उत्तर भाग में आकाशाय नमः। केतु उत्तर भागे अश्विन कुमारी नमः। सूर्य का उत्तर भाग में विष्णुस्वती नमः। तत्रैव क्षेत्रपालाय नमः। पूर्वोक्त प्रकारेण पूज्य तथा मंडप द्वये पूर्वाधिक्रमेण पूर्व दिक्षु दिक्पालेन पूजयत। पूर्व तरफ में पूजा कर दीजिए। पूर्वे पूर्व इंद्राय नमः स्थापयामि पूजयामि इंद्राय नमः। आग्नेय तरफ में आग्नेय नमः। दक्षिण तरफ में यमाय नमः। नैऋत्य में नैऋत्य नमः। पश्चिम में वरुणाय नमः। वायव्य में वायव्य नमः। उत्तर में कुबेराय नमः। ईशान में ईशानाय नमः। पूर्व ईशान मध्ये पूर्व और ईशान का मध्य मध्य ब्राह्मणे नमः। नैऋत्य वरुण मध्ये अनंताय नमः। इंद्राग्निर्मध्ये धूम्रास्तुभ्य नमः। इंद्रादि मध्ये ओम चंद्रमा मनसो जातसो जायता सोजाता प्राण समुदाय जायता। प्राण समुदाय जायता। आज्यं चावर्ति संयुक्तं यदिनं योजितं मया दीपं क्रियाण देवेश त्रैलोक्यां तिमिरापहं। धूप दीप करने के बाद हाथ में जल छिड़क लीजिएगा। धूपम आघ्रापयामि प्रत्यक्ष दीपम दर्शयामि। धूप हस्तो प्रक्षाल्य। चलिए अभी बलिदान सब अक्षत एक जगह कर दीजिएगा और उसमें थोड़ा दही डाल दीजिएगा। बलि दे रहे हैं। इस लोग को जितना भी ग्रह है उन लोग को सबको बलि दे रहे हैं। Gracias.